अस्तु अन्यः बलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः। सर्वेभ्यः नमो नमः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अत्र सप्त षट्षष्टितमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तत्र गते पाठे सप्तषष्टितमः श्लोकः पठितः। तत्र अतिशयस्य चतुर्दशसु नामसु तीव्रैकान्तनितान्तानि गाढबाढदृढानि च क्लीबे शीघ्राद्यसत्त्वे स्यात् त्रिष्वेषां सत्त्वगामी यत् इति पठितवन्तः। अद्य तावत् वयम् अग्रिमे श्लोके पश्यामः यत् कः विशेषः अस्ति। वस्तुतः सप्तदश कुबेरस्य नामानि इदानीं पठनीयानि सन्ति। एवञ्च सप्तषष्टितमस्य पाठस्य आरम्भः अस्माकं क्रमे भवति इत्यपि अस्ति। अहं फलकं दर्शयामि। फलकं दृश्यते खलु मम? हरिः ओम्। श्रूयते महोदय। फलकं दृश्यते दृश्यते? अपि। दृश्यते दृश्यते। हम्म, धन्यवादः। तर्हि सप्तदशसु कुबेरनामसु एकं पद्यम् अग्रे पठामः। अष्टषष्टितमं पद्यम्। कुबेरस्त्र्यम्बकसखो यक्षराट्गुह्यकेश्वरः मनुष्यधर्माधनदो राजराजो धनाधिपः इति। प्रथमम् एव नाम भवति अत्र कुबेरः। तत्र तस्य व्युत्पत्तिसमये कथयति। कुत्सितं बेरम् अर्थात् शरीरम् अस्य कुष्ठित्वात्। नाम अस्य शरीरं कुत्सितम् अस्ति, कुष्ठरोगपीडितम् अस्ति। तदर्थं पुराणप्रसङ्गः द्रष्टव्यः भवति। अतः गतिसमासेन कुबेर इति शब्दः सिद्धः भवति। न कुत्सितं बेरं यस्य वेरम् अस्य। तर्हि तु बहुव्रीहिः ग्राह्यः। कु अपि च बेर इत्यनयोः अन्यपदार्थे समासः भवति। एवमत्र ज्ञातव्यम्। यदि धनम् अधिकमस्ति कुबेरः भवन्ति। आम्। परन्तु तस्य तदेन शरीरं सम्यक् नास्ति। शरीरं कुत्सितम् अस्ति कुष्ठरोगकारणात्। अग्रे कथयति कुत्सायां क्विपि शब्दोऽयं शरीरं बेरमुच्यते। तत्र कुत्सायां क्विपि क्विप् प्रत्ययः अस्ति। प्रायः क्विपः प्रसङ्गः उच्यमानः अस्ति। शब्दोऽयं शरीरं बेरमुच्यते। शरीरार्थे बेर शब्दः प्रयुक्तः वर्तते। तर्हि बेर तु कोऽपि धातुरपि नास्ति खलु। क्विपः प्रसङ्गः कथमत्र मध्ये आनीतः? एकवारं द्रष्टव्यं। बेर
बेर् इति तु धातुः कोऽपि नास्ति। बीर अपि नास्ति, वेर इत्यपि नास्ति, वीर इत्यपि नास्ति। हम्म, तर्हि क्षन्तव्यम्। व्याख्यातुः एषा पङ्क्तिः चिन्तनीया। कुत्सायां क्विपि। कुत्सार्थकः क्विप् विहितः अस्ति वा? शब्दोऽयं शरीरं बेरमुच्यते। हम्म, तर्हि क्विप् अत्र क्विप् द्विविधः भवति। एकः तु कृत् क्विप्, अपरः सनादिः क्विप्। कृत् क्विप् कर्तृर्थे विधीयते। सनादिः क्विप् आचारार्थे विधीयते। सर्वप्रातिपदिकेभ्यः आचारे क्विबा वक्तव्यः इति तत्र कृष्णवत् आचरति, कृष्ण इव आचरति, कृष्णति। कृष्णशब्दात् क्विप् इति सनादिः विधीयते, तस्य धातुत्वं निर्मीयते इति तत्र प्रयोजनं भवति। ततः सुबुद्वत्तिः भवति कृष्णति, कृष्णतः, कृष्णन्ति इति रूपाणि सिद्ध्यन्ति। किन्तु अत्र व्याख्याता कुत्सायां क्विपि नाम कुत्सार्थे कश्चन क्विप् प्रत्ययः विहितः अस्ति वा तद् द्रष्टव्यम्। महोदय क्षम्यतां महोदय, क्वचित् विप् इति प्रातिपदिकेभ्यः अपि विधीयते। आम्, अत्र तादृशं विवक्षिता अस्ति महोदय। ताथान्त नास्ति, न तदेव अत्र चर्चा एव क्रियमाणा अस्ति भवद्भिः सह मया। निर्णयः कोऽपि न उच्यते। अहमपि पङ्क्तिम् अवगन्तुं यतमानः। नाम क्विप् तु द्विविधः एव अस्ति अष्टाध्याय्याम्। तर्हि तदेव यः धातोः विधीयते, यश्च प्रातिपदिकात् विधीयते। प्रातिपदिकात् आचारार्थे नाम आचरणार्थे विधीयते, धातोः कर्तृर्थे विधीयते। अन्यविधः क्विप् तु न लक्ष्यते। तर्हि अत्र यद् कथयन् अस्ति ग्रन्थकारः व्याख्याता कुत्सायां क्विपि, पाठभेदः अपि द्रष्टव्यः अस्याः पङ्क्तेः। शब्दोऽयं शरीरं बेरमुच्यते। पङ्क्तिः कथं समन्वयनं करणीयं, क्विप् कस्मात् अस्ति, कथमस्ति, अपि च बेर् इति शब्दः कल्पद्रुमे तु न लक्षितः, अमरकोशे अस्ति वा इति द्रष्टव्यम् अग्रे गत्वा। बेर तत्रापि न दृश्यते। अतः एषा पङ्क्ति अनुसन्धेयः अस्ति। अग्रे पठामः। कुबेरः कुशरीरत्वान्नाम्ना तेनैव सौङ्कितः इति वायुपुराणं। नाम वायुपुराणे प्रसङ्गः अस्ति यत् कुबेरः कुशरीरी अस्ति, तस्य शरीरं सम्यक् नास्ति। पौराणिकी कथा स्यात्। द्रष्टुं तस्य शरीरे कुष्ठरोगः भवति, सुन्दरं शरीरं नास्ति, रोगयुक्तं शरीरम् अस्ति, तथापि सः धनस्वामी इति उच्यते। धनदः, धनाधिपः इत्यादीनि अग्रे नामानि आगमिष्यन्ति। एका व्युत्पत्तिः एषा एषा पङ्क्तिः चिन्तनीया। ममापि स्पष्टा नास्ति एषा पङ्क्तिः, द्रक्ष्यामः अग्रे। यद्वा कुम्भति धनं नाम अन्यः अपि एकः व्युत्पत्तिप्रकारः। कुबि आच्छादने नाम धनम् आच्छाद्य तिष्ठति। कुम्भेर्नलोपश्च इत्यनेन रक् भवति। अपि च तत्र अस्य रकः र अवशिष्यते, न लोपः अपि भवति। तर्हि हा, किमुक्तं? कुम्भति धनम्। हा, रक् न एरक् क्षन्तव्यम्। कुम्भेर्न लोपश्च इत्यनेन एरक् प्रत्ययः भवति। धातोः इदित्वा लब्धः यः नुम् तस्यापि लोपः भवति। अतः कुब एर कुबेर इति सिद्ध्यति।
एवमपि कश्चन व्युत्पत्तिप्रकारः अत्र उक्तः अस्माभिः अवधेयः विकल्पेन। पूर्वं या पङ्क्ति कुत्सायां क्वपि यद् अस्ति तस्याः पङ्क्तेः तु समन्वयनं द्रष्टव्यम्। अस्याः पङ्क्तेः पाठभेदमपि अहं द्रष्टुम् इच्छामि। सद्यः पाठभेदः मम सविधे नास्ति। तथापि भवतां मनस्सु यदि अस्याः पङ्क्तेः समन्वयनं किमपि स्फुरति भवन्तः माम् अपि पाठयन्तु। अस्तु। महोदय कुश्री रत्वात् इति को अर्थः? कुशरीरत्वात् नाम कुशरीरम् अस्ति तस्य। कुशरी। हाँ, शरीरं सुन्दरं नास्ति, कुष्ठरोगयुक्तम् अस्ति इति भावः इति अस्ति अत्र विषयः। अवगतम्। ततः नमस्ते महोदय। हाँ, कुबेरः यक्षः वा? न ज्ञायते, तद् द्रष्टव्यम्। अत्र तु यानि नामानि 17 कुबेरस्य दत्तानि तत्र अस्ति खलु अग्रे यक्षराट्। अस्तु अस्तु। यक्षः यक्षविशेष, यक्षाणां राजा इति, यक्षेषु राजते इति अत्र पश्यन्तु। यक्षेषु राजते एषः। तर्हि यक्षेषु विराजते अथवा राजते तर्हि सः यक्षः भवितुमर्हति इत्यपि अस्ति। भवतु। अग्रिमं नाम अस्ति त्र्यम्बकसखः। त्र्यम्बकस्य सखा इत्युच्यते। त्र्यम्बकम् इति शिवस्य नाम अस्ति। त्रीणि सूर्यचन्द्राग्निरूपाणि अम्बकानि नाम नेत्राणि यस्य सः त्र्यम्बकः। सः कः? शिवः। तस्य सखा एषः भवति। उभयो मैत्री स्यात्। सः उभयो मैत्र्याः प्रसङ्गः अपि द्रष्टव्यः। तत् पुराणेषु लभ्यते। अत्र समासान्तः टच प्रत्ययः भवति। राजाः सखिभ्यश्टच त्र्यम्बकसखी, ततः टच टचः अवशिष्यते। इ इत्यस्य लोपः भवति। त्र्यम्बकसख त्र्यम्बकसखः एवमस्ति। यक्षराट्, यक्षेषु राजते। तर्हि यक्ष इति उपपदे राजृ दीप्तौ इति धातोः सत्सु इत्यादि सूत्रद्वारा क्विप् भवति, तस्य सर्वलोपः भवति। ततः व्रश्च व्रश्च इत्यनेन जकारस्य षकारः, तस्य जश्त्वेन डकारः, विकल्पेन चर्त्वे यक्षराट् यक्षराड् इति रूपद्वयं लभ्यते इति अस्ति। ततः गुह्यकेश्वरः। गुह्यं कायति। आदौ गुह्यकशब्दस्य व्युत्पत्तिं कथयति। गुह्यं कायति। तर्हि प्रकृते गुह्य इति उपपदे सति कै शब्दे कै इति धातुः भवति, कायति इत्यर्थः। आतोनुपसर्गे कः इत्यनेन कप् प्रत्ययः भवति। गुह्य कै अ, क एतस्य अ अवशिष्यते। धातो ऐकारस्य आयादेशः, एवं खलु। गुह्यकाय गुह्यकाय। आदेच उपदेशेषिति। आदेच उपदेशेषिति इत्यनेन आत्वं स्यात्। एवं खलु। सम्यक् सम्यक्। आत्वं भवति न करि न इत्यस्य न का। सम्यक्। अस्माभिः तु गुह्यक इति साधनीयमादौ, गुह्यकाय इति न साधनीयं। क्षन्तव्यः। सम्यक् वदति भवती। ऐकारस्य आत्वं गुह्य का अ, पुनः आतुलोपीठि चैतन्येन आलोपः गुह्य क गुह्य क इति सिद्ध्यति। ततः षष्ठी समासः क्रियते। गुह्यकानाम् ईश्वरः तत्र गुह्यकेश्वरः इति भवति। गुह्यकानाम् ईश्वरः इत्युक्ते अर्थः किम् अस्ति महोदय? तद् इदानीं गुह्यं कायति इत्युक्तं खलु। गुह्यम् इत्यस्य कः अर्थः? गुप्तं। गुप्तं किल? गुप्तं करोति वा? किं करोति? धनं गुप्तं करोति इति कारणात्। रहस्यं वा। आम् आम् अस्तु। तत्
कायति, यानी अत्र कायति इत्यत्र कै इति शब्दार्थकः धातुः भवति। तत्र अर्थः कः भवति तर्हि? तर्हि द्रष्टव्यमत्र, नाम इदानीं गुह्यकशब्दस्य साक्षात् अर्थं यदि पश्यामः तर्हि देवयोनिविशेषः, देवेषु एव कश्चन भेदविशेषः भवति, गुह्यकः। तर्हि रहस्यं वदति, गुह्यं नाम रहस्यम् अथवा गुप्तं, वदति यः सः गुह्यकः अथवा ये ते गुह्यकाः, देवतुल्याः, देवत्वतुल्याः ते भवन्ति, नाम देवयोनिविशेषाः भवन्ति इति कल्पद्रुमे अस्ति। तेषां देवयोनिविशेषाणाम् एषः ईश्वरः भवति इति अस्ति। अस्ति महोदय, गुह्यकानाम् ईश्वरः इति तत्र। ततः अग्रिमः शब्दः भवति मनुष्यधर्म। मनुष्यस्य इव धर्मः नाम आचारः, आचरणम्। श्मश्रुलत्वादिर्वा अस्य, नाम मनुष्यस्य इव आचरणम् अस्य वर्तते। श्मश्रुलत्वादिर्वास्य, नाम यथा मनुष्याणां श्मश्रु अस्ति तथा अस्य श्मश्रु अस्ति वा, एतदपि द्रष्टव्यं, पुराणमेव तत्र प्रमाणम्। तर्हि लत्वादिर्वास्य, लत्वेन किं विवक्षितमत्र? शब्दद्वयमत्र भवितुं, शमश्रुलः, शमश्रुलाति इति शमश्रुलः इत्यपि भवितुमर्हति। श्मश्रुः इत्युक्ते किं? श्मश्रु वा? बियर्, बियर् दाढि, दाढि, बियर्ड्। ओके ओके। बियर्ड् तु इति। श्मश्रु इति अस्ति किल, श्मश्रु अस्ति वा महोदय? आम्, श्मश्रु। श्मश्रु इति अस्ति न, श्मश्रु इति नास्ति, श्मश्रु। ओ, हा, श्मश्रु एव अस्ति। अस्तु हा, अस्तु अस्तु, क्षम्यताम्। तथा अस्ति। अतः एवं सर्वः अपि अर्थः तु पुराणे एव द्रष्टव्यः। तस्य श्मश्रूणि सन्ति वा, अथवा श्मश्रुं लाति इति श्मश्रुलः, तर्हि श्मश्रुम् आनयति, उत्पादयति यः सः श्मश्रुलः इति कथम् अर्थसमन्वयनं, तदर्थं पुराणप्रसङ्गः द्रष्टव्यः। अत्र अस्मिन् विषये अहं विस्तरेण न जानामि, किन्तु मनुष्यस्य इव तस्य आचरणम् अस्ति, अतः स मनुष्यधर्मा इति अस्ति तस्य नाम। तर्हि मनुष्य तत्र महोदय, यथा मनुष्यस्य श्मश्रु आगच्छति तद्वद् महोदय। तद्वत् स्यात्, किमपि तादृशी विवक्षा स्यात्। अपि च अत्र मनुष्यस्य इव धर्मः इति बहुव्रीहौ, मनुष्यधर्म इति बहुव्रीहि समासान्तात् अनिच् समासान्तः प्रत्ययः भवति, धर्मादनिच् केवलात्। अनिचः अन् इति अवशिष्यते, मनुष्यधर्म अन्, यस्येति च इत्यादिकं कृतं मनुष्यधर्मन्। तथा मनुष्यधर्म, मनुष्यधर्माणौ, मनुष्यधर्माणः एवं रूपाणि भवन्ति। अत्र नकारान्तः शब्दः एषः भवति, मनुष्यधर्मन्, शर्मन् इत्यस्य शर्मा, शर्माणौ, शर्माणः एवं रीत्या। अग्रिमः शब्दः अस्ति धनदः, धनं दयते। देङ् पालने इति धातुः भवति, नाम धनस्य रक्षां करोति एषः, अत एव अस्य सविधे धनं भवति। धनं कस्य सविधे भवति? यः रक्षां करोति, यः सर्वं क्षणाभ्यन्तरे एव व्ययं कृत्वा नाशयति, सः तु धनदः न भवति खलु। आम्, तर्हि अत्र धन इति उपपदे दे धातोः आतोनुपसर्गकः इत्यनेन कप्रत्ययः, धातोः आत्वम्, आलोपः, तर्हि धनदः इति रूपं तत्र सिद्धं भवति। धनं ददाति इत्यस्मिन्नपि धनतः न भवति। भवितुमर्हति, तथापि भवितुमर्हति। अस्तु।
अत्र तु रक्षणार्थे इति अस्ति इति उक्तं किल अनर्थः परन्तु सः धनं ददाति इति अस्ति वा नास्ति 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 रक्षति तावदेव। इति द्रष्टव्यम्। ततः अग्रिमं नाम अस्ति राजराजः। राजन् शब्दः अत्र यक्षाणां विषये प्रयुक्तः वर्तते। राज्ञां नाम यक्षाणाम् एषः राजा भवति। तथा अस्ति। तर्हि अत्रापि राजाः सखिभ्यश्च चित्तेन समासान्तः टच् प्रत्ययः भवति। राजराजः, राज्ञामपि राजा अस्ति एषः। परन्तु अत्र ते राजानः यक्षाः गृहीताः सन्ति। धनाधिपः न अग्रे किमपि वदति खलु। यक्षे चन्द्रे च राजा स्यात् इति त्रिकाण्डकोशः। यक्षार्थे अपि राजन् शब्दः प्रयुज्यते, चन्द्रार्थे अपि प्रयुज्यते। हम्म, हम्म, एवं धनानाम् अधिपः, धनाधिपः अग्रिमः शब्दः अस्ति खलु। अधिपः नाम स्वामी, षष्ठी समासः अत्र भवति। एवमस्ति। तर्हि अग्रिमं पद्यम् अग्रिमे पाठे पठिष्यामः। एषा पङ्क्तिः चिन्तनीया अस्ति, भवन्तः अपि विचारयन्तु, किमपि ज्ञातं चेत् सूचयन्तु। पाठभेदमपि एकवारं पश्यन्तु, अहमपि प्रयतिष्ये द्रष्टुम्। अत्र क्विपः प्रसङ्गः पङ्क्तेः समन्वयनं कर्तुं मम ज्ञानं पर्याप्तं नास्ति, ज्ञात्वा एव वक्तुं शक्ष्यामि मान्यः। अद्यतनपाठमादाय कश्चन प्रश्नश्चेत् वदन्तु। महोदय वेर इति अपि भवितुमर्हति खलु। वकारः इति वा दन्त्योष्ठ्यः? वबयोर् वबयोरभेदः। तर्हि सः शब्दः अपि दृश्यते खलु। दृश्यते, कल्पद्रुमे अस्ति शरीरम्। परन्तु तस्य प्रकृतिप्रत्ययं न निर्दिष्टं तत्र। कुत्सितः शरीरः। शरीरम् इत्येव अर्थः वेरम् इत्यस्य कल्पद्रुमे। सः तत्तु तु बौना आसीत् खलु, ड्वार्फ्। स भवितुमर्हति, तदर्थं पुराणप्रसङ्गः द्रष्टव्यः। वेरशब्दः कुत्रचित् अमरकोशे व्याख्यातः वा शरीरपर्यायेषु इत्यपि द्रष्टव्यं, ततः किमपि क्लू लभ्येत इत्यपि अस्ति। अतः तथा एकवारं पश्यन्तु, समूहे स्थापयन्तु विषयम्, अथवा अग्रिमपाठे अपि चर्चितुं शक्नुमः। तर्हि चिन्तयामि अद्यतनश्लोके भवतां स्पष्टता स्यादेव। अग्रिमे वासरे अग्रिमं पद्यं पठामः। मन्दं मन्दं चरैवैति। सम्यक्, तर्हि मङ्गलं कुर्मः। अस्तु महोदय। आं महोदय। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सर्श्रिये चामृताय च। एवञ्च स्वर्गवर्गस्य षट्षष्टितमः पाठः, सप्तषष्टितमः पाठः, अष्टषष्टितमश्च श्लोकः अद्य अस्माभिः पठितः। पुनः अग्रे मिलामः। सर्वेभ्यः नमो नमः।